श्रीगणाधीशस्तोत्रम्। करदम् उवाच केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतम् योगाकारस्वरूपं तं ब्रह्मेशं भज मानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र ह्यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीशश्चित्ते नित्यं प्रतिष्ठितः। चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्चर्यं तथैव च। योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने। तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। करदम् उवाच केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतम् योगाकारस्वरूपं तं ब्रह्मेशं भज मानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र ह्यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीशश्चित्ते नित्यं प्रतिष्ठितः। चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्चर्यं तथैव च। योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने। तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। करदम् उवाच केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते
तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतम्। योगाकारस्वरूपं तं ब्रह्मेशं भज मानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने। य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं। गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने। नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र ह्यन्ते गच्छति महामते। तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं। तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा। मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीशश्चित्ते नित्यं प्रतिष्ठितः। चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सृज्य तदैश्चर्यं तथैव च। योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने। तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। करदम् उवाच केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते। तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतम्। योगाकारस्वरूपं तं ब्रह्मेशं भज मानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने। य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं। गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने। नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र ह्यन्ते गच्छति महामते। तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं। तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा। मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीशश्चित्ते नित्यं प्रतिष्ठितः। चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सृज्य तदैश्चर्यं तथैव च। योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने। तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। करदम् उवाच केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते। तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं
शान्तियोगप्रदं मतम् योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम् ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माजातमिदं यत्र ह्यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीशश्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् करदम् उवाच केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतम् योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम् ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माजातमिदं यत्र ह्यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीशश्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् करदम् उवाच केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतम् योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं
सर्वाधारो महामुने। य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तम्। गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने। नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र ह्यन्ते गच्छति महामते। तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकम्। तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा। मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीशश्चित्ते नित्यं प्रतिष्ठितः। चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सृज्य तदैश्चर्यं तथैव च। योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने। तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। करदम् उवाच केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते। तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतम्। योगाकारस्वरूपं तं ब्रह्मेशं भज मानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने। य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तम्। गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने। नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र ह्यन्ते गच्छति महामते। तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकम्। तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा। मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीशश्चित्ते नित्यं प्रतिष्ठितः। चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सृज्य तदैश्चर्यं तथैव च। योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने। तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। करदम् उवाच केनोपायेन भो वत्स योगशान्तिः प्रलभ्यते। तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतम्। योगाकारस्वरूपं तं ब्रह्मेशं भज मानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने। य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशानं
वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र ह्यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीशश्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् करदम् उवाच केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतम् योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम् ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र ह्यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीशश्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् करदम् उवाच केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतम् योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम् ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं
वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माजातमिदं यत्र ह्यन्ते गच्छति महामते तद्वेदे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीशश्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सृज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् इति श्री मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रम् श्रीगणेशार्पणमस्तु। ओम श्री गणेशाय नमः।